हरि ओम श्री गुरुभ्यो नमः। అందరికీ నమస్కారం. నా పేరు అశ్వత్ కకిరాల. మా గురుగారి పేరు రామ్మోహన్ గారు. ఇంకా నేను ఈరోజు దక్షిణామూర్తి స్తోత్రం చదువుపోతున్నాను. శాంతి పాతః ఓం యో బ్రహ్మాణం విదదాతి పూర్వం यो वै वेदांश्च प्रहिणोति तस्मै तं देवमात्मबुद्धिप्रकाशं मुमुक्षुर्वै शरणमहं प्रपद्ये. ध्यानम् ॐ मौनव्याख्या प्रगतित परब्रह्मतत्त्वं युवानं वसिष्ठान्ते वसदृशिगणैरावृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलितचिन्मुद्रमानन्दमूर्तिं स्वात्मारामं मुदितवदनं दक्षिणामूर्तिमीडे. वटविटपि समीपे भूमिभागे निषन्नं सकलमुनिजनानं ज्ञानदातारमारात् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवं जननमरणदुःखश्चेतदक्षं नमामि. चित्रं वटटरो मूले वृद्धशिष्या गुरुर्युवा गुरोस्तु मौनव्याख्यानं शिष्यास्तु छिन्नसंशयः. निधये सर्वविद्यानां विसजे भवरोगिणां गुरवे सर्वलोकानां दक्षिणामूर्तये नमः. ॐ नमः प्रणवार्ताय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः. चिद्घनाय महेशाय वटमूलनिवासिने सच्चिदानन्दरूपाय दक्षिणामूर्तये नमः. ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः. अंगुस्ततर्जनी योगमुद्रा व्याजेन योगिनां श्रुत्यर्थं ब्रह्मजीवैक्यं दर्शयन् योगता शिवः. ॐ शान्ति शान्ति शान्तिः. विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायया बहिरीवोद्भूतं यथा निद्रया. यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नम. इदं श्रीदक्षिणामूर्तये. बीजस्यान्तरिवाङ्कुरो जगदिदं प्राणिर्विकल्पं पुनः माया कल्पितदेशकालकलना वैचित्र्यचित्रीकृतम् मायावीव विजृम्भयत्यपि महायोगी वयस्वेष्टया. तस्मै श्रीगुरुमूर्तये नम. इदं श्रीदक्षिणामूर्तये. यस्यैव स्फुरणं सदात्मकमसत्कल्पार्धकं भासते साक्षात् तत्त्वमसीति वेदवचस यो बोधयत्याशितान्. यः साक्षात्करणाद् भवेन पुरनावृत्तिर्भवां बहुनिधौ तस्मै श्रीगुरुमूर्तये नम. इदं श्रीदक्षिणामूर्तये. नानाचित्रघटोदरस्थितमहादीपप्रभाभास्वरं ज्ञानं यस्य तु चक्षुरादिकरणाद्वारा बहिस्पन्दते जानामीति तमेव भान्तमनुभात्ये तत्समस्तं जगत्. तस्मै श्रीगुरुमूर्तये नम. इदं श्रीदक्षिणामूर्तये. देहं प्राणमपीन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदुः स्त्रीबालान्धजडोपमस्तहमिति भ्रान्ता वृषंवादिनः मायाशक्तिविलासकल्पितमहाव्यामोहसंहारिणे. तस्मै श्रीगुरुमूर्तये नम. इदं श्रीदक्षिणामूर्तये. राहुग्रस्तदिवाकरेन्दुसदृशो माया समाच्छादनात् सन्मात्रकरणोपसंहरणतो यो भूत्सुषुप्तः पुमान् प्रागस्वाप्समिति प्रबोधसमये यः प्रत्यभिज्ञायते
तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। बाल्यादिष्वपि जाग्रदादिषु तथा सर्वास्वस्थास्वपि व्यावृत्तास्वनुवर्तमानमहमित्यन्तः स्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजतां यो मुद्रया भद्रया। तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। विश्वं पश्यति कार्यकारणतया स्वस्वामी सम्बन्धतः शिष्याचा च तथैव पितृपुत्राध्यात्मना वेदतः स्वप्ने जागृति वाय एष पुरुषो माया परिभ्रामितः। तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। भूरम्भांस्यनलो नीलोऽम्बरमहर्नाथो हिमांशुः पुमान् इत्याभाति चराचरात्मकमिदं यस्यैव मूर्त्यष्टकम् नान्या किञ्चन विद्यते विमृशतां यस्मात् परस्माद् विभो। तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। सर्वात्मत्वमिति स्फुटीकृतमिदं यस्मादमुष्मिं स्तवे तेना स्वशर्वनाथदर्थमनना ध्याना च संकीर्तना सर्वात्मत्वमहाविभूतिसहितं स्यादीश्वरत्वं स्वतः सिद्ध्येत् तत्पुरनाष्टदा परिणतं चैश्वर्यमव्याहतम् इति श्री आशंकराचार्य विरचितं दक्षिणामूर्ति स्तोत्र संपूर्णम्। नमस्कार। Thank you everybody.